प्रभावशाली बर्ताव करे आपका बचाव। विकृताकार वाग्वेश चेष्टादेह कुहकात् भवेत्। हास्यो हासस्थायी भावः श्वेतः प्रथम दैवतः। अयि रसिकाः रसाप्लाविताः च वार्तावली दर्शकाः, अयमहं नीतीश भारद्वाजः प्रणामपूर्वकम् उपस्थितः अस्मि भवतां सर्वेषाम् अभिवादनाय। एतस्मिन् हास्य रस विशेषाङ्के अत्रोपस्थितः वार्तावली प्रवाचन दायित्वं निभालयन् अहं गवीश द्विवेदी अपि प्रस्तौमि नमः तत्र भवद्भ्यः सर्वेभ्यः। वार्तावल्याः रसमये अंके यत्र भवेत् रसानां चर्चा, हास्यरस संबंधिनी परिचर्चा वा तत्रैव यथा प्रभागं भवेत् प्रस्तुतिः केन्द्रजादि प्रभागानामपि। अधुना सर्वादौ सरामः सुभाषित प्रभागं प्रति। प्रसादे सर्व दुःखानां हानिरस्योपजायते प्रसन्न चेतसो याशु बुद्धिः पर्यवतिष्ठते। शांति होने पर समग्र दुखों का अंत हो जाता है और प्रसन्नचित पुरुष की बुद्धि शीघ्र ही स्थिर हो जाया करती है। Having attained peace, one becomes free from misery. For when the mind gains peace, right discrimination follows. शोभनं सुभाषितम्। सुभाषितावलोकनात् परं क्रमः अस्ति जागतिक घटनाक्रम प्रदर्शनस्य। एतदर्थमेव उपकल्पितः अस्ति प्रवाहि वार्ता प्रभागः। आयान्तु तावत् अवलोकयामः गत साप्ताहिकीः प्रमुखाः काश्चन वार्ताः प्रवाहमय स्वरेण। लोकसभा निर्वाचनानि आलक्ष्य सर्वेषां राजनीतिकदलानां शीर्षनेतारः अनारतं प्रचारकार्ये संलग्नाः सन्ति। ध्येयं यत् सामान्य निर्वाचनानां तृतीयचरणाय मे मासस्य 7 दिनाङ्के मतदानं भविष्यति। अरविंदर सिंह लवली इत्यसौ दिल्ली कांग्रेस प्रदेशाध्यक्षपदात् स्वकं त्यागपत्रं दत्तवान्। कांग्रेस दलीयस्य सिद्धान्तस्य विरुद्धं मिथ्या निर्मित दुर्भावनापूर्ण भ्रष्टाचारारोपेषु सत्सु अपि आम आदमी पार्टी इत्येतेन दलेन सह मैत्री स्थापन प्रयासानां दुःखेन तेन त्यागपत्रं दत्तम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः मे मासस्य 8 दिनाङ्कं यावत् हिमाचल प्रदेशस्य यात्रायामस्ति। स्वीय यात्रावधौ सा शिमला नगर्याः मशोबरा स्थिते राष्ट्रपति भवने स्थास्यति अथ अनेकेषु कार्यक्रमेषु च भागग्रहणं करिष्यति। उत्तराखण्डे वनम् अग्निना जाजुल्यमानमस्ति। अधुना यावत् अग्नेः 64 घटनाः समक्षम् आयाताः। 75 हेक्टेयरमितं वनक्षेत्रं च दावानलेन क्षतिग्रस्तम्। वन विभागः सेनायाः सहयोगेन अनारतम् अग्निं शामयितुं प्रयासरतः अस्ति। अद्यत्वे देशे अनेकानि राज्यानि प्रचण्डोष्णेन पीडितानि सन्ति। तत्रैव ऋतुविज्ञान विभागेन सोमवासरं यावत् पूर्वोत्तर राज्येषु अतिवृष्टेः सम्भावनास्ति प्रकटिता। ब्राजील देशस्य दक्षिणराज्ये रियो ग्रांडे डो सुल इत्यत्र अतिवृष्टिकारणेन 30 जनाः मृत्युमुपगताः। तत्र अनेकेषु नगरेषु मार्गाः नदीषु परिवर्तमानाः दृश्यन्ते। दर्शकाः, अधुना वार्तावलोकनात् परं क्रमः अस्ति वृत्तप्रस्तुतेः। आम्, यतः हास्यरस विशेषाङ्कः एषः, अतः वृत्तमपि अस्ति इह एतद्रसाधारितमेव। तर्हि पश्यामः हास्यरसमाहात्म्यख्यापकं विशेषवृत्तम् एतत्। भासो भासः कविकुलगुरु कालिदासो विलासः इति वचनं ध्यायं ध्यायं नाट्यमञ्चनं जायते तत्र प्रहसनं तु विशेषायते।
रूपक भेदेषु तावत् हास्यरस परिपूरिते प्रहसने उपहासः परिहासः विडम्बनामात्रं व्यङ्ग्यं च प्रतिपदं प्रस्तूयन्ते। यद्यपि जिह्वानुसारिणः षड्रसाः साधारणसृष्ट्याम् इति कः न जानीते, परं भावभूम्यनुगुणं भावानुकृतिपरस्य नाट्यस्य अनुगुणं तु न्यूनातिन्यूनं नवरसाः सर्वतः एव स्वीकृताः। यत्र रसराजस्य शृङ्गारस्य अधिकोपकारकत्वं भजते हास्यरसः। अथ एतद्धि हास्यं कुतः इति जिज्ञास्यते सति प्रहसनं हास्यरसप्रधानं भवति। हास्यं कस्मात् भवति? भरतेन उक्तं शृङ्गाराद्धि भवेद् हास्यः, किन्तु तत्र अनौचित्यम् अपेक्षितम्। लोकदृष्ट्या शास्त्रदृष्ट्या यत्र क्वचित् अनौचित्यं भवति तदा हासः भवति। प्रसंगे अनौचित्य प्रवृत्ति मात्रे परिनिष्ठितं भवति एतद् हास्यम् इति न प्रत्युत विदूषकादीनां विविधपात्राणां यदपि भवति कृत्यजातं तद् वस्तुतः अनेकलक्ष्यान्वितम् अपि शक्यते अनुभवितुम्। सत्यपि एवं किमर्थं हि एतस्मै हासाय हास्याय वा दीयते प्राधान्यम्? अथ च कथमिव मानवजीवनं तद्गतस्वास्थ्यं वा सुप्रभावयति चित्तप्रसादकं हि हास्यं? तदा आप्यते उत्तरमेवम्। यदा वयं हसामः तदा अस्माकं शरीरं एंडोर्फिन् इति शरीरस्य प्राकृतिकं फील गुड रसायनं मुञ्चति, येन आरामस्य सन्तुष्टेः च भावः प्रवर्धयति। यस्मिन् काले मानसिक स्वास्थ्य विकाराः वर्धन्ते, हास्यं मानसिक स्वास्थ्य रोगेषु सकारात्मकं सहायं कर्तुं शक्नोति। वस्तुतः हासस्य हास्यरसस्य किं वा एतद्रसान्वितानाम् अनेकविधग्रन्थानां च शास्त्रीयं लौकिकं हि समीक्षणं विभाव्येत चेत् तदा अन्योक्तिद्वारा कूटोक्तिद्वारा च येषां केषामपि कुत्सिताचाराणां रोधमात्रलक्ष्यस्य हास्यतत्त्वस्य माहात्म्यम् अधिकमेव विशदितं जायते नाम। उपसरामि सुन्दरीं परिहरामि वेदनाम्, उपसरामि सुन्दरीं परिहरामि वेदनाम्, भूलोकमेनकामा स्पृशामि सत्वरम्। समग्रतः हास्यरस प्राधान्यं हास्य दिवस समायोजनादिभिः न एषु दिवसेषु एव प्रदीयमानम्, अपितु समाजदर्पणभूते साहित्ये, तत्रापि विशिष्टे संस्कृते साहित्ये सैद्धान्तिकैः लौकिकैः च आचारप्रचारादिभिः चेतः प्रसादकं हास्यम् अवाप्यते सुहास्यस्वरूपे। नारायणदत्तमिश्र विहितं वार्तावलीवृत्तं डीडी न्यूज़। जिन्होंने यूज किया है वो जानते हैं असली हींग का स्वाद। MDH सुपर हींग, शुद्धता का असली तड़का। MDH। अच्छी चीजों में समय लगता है, खूबसूरती निखारने में वक्त लगता है। ब्यूटीफुल डिजाइन टेक टाइम, लेकिन KYC अपडेट मिनटों में। KYC अपडेट अब आप घर बैठे बैठे भी कर सकते हैं। रजिस्टर्ड ईमेल, रजिस्टर्ड मोबाइल नंबर, ऑनलाइन बैंकिंग से, आधार OTP बेस्ड eKYC से, या फिर वीडियो KYC से। यहाँ तक कि अकाउंट भी घर बैठे बैठे खोला जा सकता है। RBI कहता है, इन्हीं से सुनिए, जानकार बनिए, सतर्क रहिए। तेरी होने वाली मदर इन लॉ कुछ ज्यादा ही ट्रेडिशनल है। ट्रेडिशनल लोग ज्यादा इमोशनल होते हैं। तो भाई साहब अब कोई किसी की लाइफ में आग नहीं लगा पाएगा। समर कूल जो हर दिल करे कबूल। अब छोलिया हो या लोबिया, सफेद चने या काले चने, सब कुछ मजेदार बने। आज हमारे देश की तरफ आंख उठाकर देखने का कोई साहस नहीं करता। पहले हम अपने देश में डरकर चलते थे, अब हमारे दुश्मन उनके देश में भी सेफ नहीं है। 10 सालों से देश सुरक्षित है। देश की सुरक्षा के साथ कोई कॉम्प्रोमाइज नहीं। ये है मोदी की गारंटी। और मोदी जी को वोटिंग, ये है हमारी भी गारंटी। कमल का बटन दबाएं, भाजपा को जिताएं।
करें शुरुआत भारतीय ज्ञान परंपरा, संस्कृत और स्वास्थ्य के साथ। स्वास्थ्य में उपयोगी आयुष पद्धतियों का विज्ञान, संस्कृति, कला, योग का अद्भुत ज्ञान। देखिए विशेष कार्यक्रम सुप्रभातम सोमवार से शुक्रवार सुबह 7 बजे सिर्फ डीडी न्यूज पर। आज दही बड़ा खाने का मन है। वाह क्या स्वाद! असली स्वाद तो MDH दही बड़ा रायता मसाले से ही आता है। स्वागतम सर्वेषां पुनरपि। तावद् हास्यरस निरूपकात् वृत्तात् पश्चात् सरामः अग्रे। दर्शकाः अनेके विद्वद्धुरीणाः सबलं सरसं च संस्कृत प्रसार प्रचारार्थं संलग्नाः आलक्ष्यन्ते एव अस्माभिः। आम्, तेषु एव संस्कृत विद्वज्जनेषु अन्यतमः सुप्रथितः च अस्ति दिल्ली संस्कृताकादम्याः पूर्व सचिवः जीतराम भट्टवर्यः। अद्य हास्य विशेषाङ्के नवरसेषु हास्यरस माहात्म्यं तदाश्रित कवि कर्मादिकं च समीक्षितुं तेन सह एव साधितं साक्षात्काराङ्कनमेतत् प्रदर्शयामः वार्तावल्याम्। प्रिय दर्शकाः नमस्कारः। अद्य हास्य विशेषाङ्कम् एतं विशेषायितुं विशिष्टः अतिथिः अस्माभिः आहूतः अस्ति। असौ अतिथिः अस्ति भाषाविज्ञः कविः च डॉक्टर जीतराम भट्टवर्यः। महोदय, सर्वप्रथमतः तु अहं स्वागतं करोमि वार्तावल्यां भवतः। नमो नमः। नमो नमः। वस्तुतः जिह्वानुसारेण षड्रसानां प्राधान्यं भवति, परन्तु काव्यानाम् अथवा तत्र भावानां या भूमिः भवति तत्र नवरसानां प्राधान्यं भवति। अत्र नाम नवरसेषु का स्थितिः भवति नाम प्रतिरसमध्ये यदि वार्ता विधीयेत तर्हि नवरसानां किं माहात्म्यम् इति। सम्यक् उक्तं नारायण महोदय। तत्र यथा तैत्तिरीय उपनिषदि उक्तं रसः एव सः, रसं लब्ध्वा एव अयं नन्दी भवति, आनन्दी भवति। तो रसः एव सः परमात्मा अथवा जीवः, सृष्टिः मूलाधारः। तत्र किम् अस्ति यत् षड्रसेषु तु तत्र मधुरां लवणकटुकषाय तिक्तभेदात् तत्र षड्रसा भवन्ति। पदार्थविषये अपि तत्र रसस्य चर्चा वर्तते। अत्र यथा तत्र भावेषु साहित्येषु तत्र यथा तैत्तिरीय उपनिषदि उक्तं रस एव स, तस्मिन् प्रकरणे सः रसः यद् वर्तते, यः वर्तते सः नवरसेषु एव यः रसः वर्तते तस्य चर्चा वर्तते। तत्र नवरसेषु तत्र शृङ्गार, हास्य, करुण, वीर, अद्भुत, भयानक, बीभत्स, रौद्र, शान्तश्च तथा च भक्ति अपि तत्र भक्तिरसः अपि तत्र मम्मटेन तत्र चर्चा कृता, किन्तु तत्र रसगंगाधरकारेण तस्य तत्र तस्य स्वीकृति न दत्ता। अन्ये ये विद्वांसः सन्ति तेषु भरतेन तत्र 8 रसानां तत्र निर्धारणं कृतं। स तु 8 रसानामेव तत्र स्वकीये नाट्यसाहित्ये चर्चां करोति। अन्ये ये तत्र लक्षणग्रन्थकाराः सन्ति ते 9 रसानां तत्र स्वीकृतिं कुर्वन्ति। कदाचित् 12 रसानामपि। आमाम्, एवं तु वर्तते एव, किन्तु मुख्यतः तु साहित्ये 9 रसानामेव तत्र प्राधान्यं वर्तते। अथ नाम नवरसानां तु विषये चर्चा जाता, एवं परन्तु शृङ्गाररसः वस्तुतः तत्र नाम प्रधानतमः इति उच्यते। परन्तु हास्यविशेषाङ्कः अयम्, अत एव मन्ये हास्याय अपि प्राधान्यं नाम तत्र प्रदत्तं भवेत् इति तत्र जिज्ञासा अस्ति। तर्हि भवान् कथमेव निरूपयेत् यत् हास्यरसस्य अपि प्राधान्यं नूनं नाम स्यात्, अस्ति वा? यथा भवद्भिः उक्तं यत् शृङ्गारः तत्र प्रधानः वर्तते, मुख्यः तत्र रसेषु राजा इति कथ्यते। शृङ्गारस्य मूले तत्र हास्यरसः शृङ्गाररसस्य परस्परम् अन्योन्याश्रितोः रसौ स्तः। यतः शृङ्गारेण या तत्र काव्यं भवति तस्य मूले हास्यप्रवृत्तिः भवति एव। बिना हास्येन शृङ्गारस्य पूर्तिः शृङ्गारः तत्र सार्थकः न भवति। यद्यपि शृङ्गारस्य मूले हास्यः तो भवति,
किन्तु हास्यरसः विना शृङ्गारेणपि भवितुं शक्नोति तु तर्हि हास्यः एतादृशः रसः वर्तते यत् यथा जीवने यदि आनन्दस्य यदि कामना वर्तते तु हास्यरसे प्रवृत्तिः भवेत् हास्यरसस्य रचनः तत्र वयं शृण्मः तत्र हास्यस्य तु महत्त्वं वर्तते एव नाम क्षेमेन्द्रादीनां विषये अपि बहु किमपि उच्यते यत् वस्तुतः नाम क्षेमेन्द्रादयः कवयः एव हास्यरसस्य प्रतिपादकाः यदि संस्कृतवाङ्मयं वयम् अनुसरामः नाम ततः पूर्वं तथा न किमपि आप्यते एवं प्रतिभाति तर्हि भवतः कः विचारः क्षेमेन्द्रादीनां नाम विषये यत् ते एव हास्यरसस्य नूनं विशेषतः स्थापकाः कवयः किमस्ति तत्र क्षेमेन्द्रेण तत्र बहुभिः रचनाः तत्र हास्यरसे कृताः तेषु तत्र नर्ममालाः देशोपदेशः अन्यापि रचनाः सन्ति तु तर्हि हास्यरसस्य तत्र मूले किं भवति कुटोक्तिः भवति व्यङ्ग्योक्तिश्च भवति तु तर्हि क्षेमेन्द्रेण तदानीन्तने काले समाजे या विडम्बनाः आसीत् अथवा कुप्रवृत्तयः आसीन् अथवा भ्रष्टाचारः आसीत् तेषु तत्र हास्यरसे तत्र रचना कृता व्यङ्ग्यात्मके तत्र रचना व्यङ्ग्यात्मकाः रचनाः तत्र क्षेमेन्द्रेण कृतः अन्ये अपि कवयः वा तेषु अस्ति शङ्खधरः एकः वर्तते एकः राजा महेन्द्रविक्रमः वर्तते मत्तविलासः तस्य रचना वर्तते तत्र अन्ये अपि तत् भवदज्जुकीयम् अन्याः अपि रचनाः सन्ति येषां तत्र रचनाकाराणां तत्र परिचयः नास्ति तत्र अज्ञाताः सन्ति तु तर्हि हास्यस्य विषये तु तत्र यथा तत्र धनञ्जयेन तत्र 10 रूप्यके तत्र एकं काव्यं तु प्रहसनमेव तत्र तस्य उल्लेखं कृतं यत् प्रहसनमपि 10 रूप्यकेषु एकं भवेत् सदा वक्रः सदा क्रूरः सदा पूजाम् अपेक्षते कन्या राशिस्थितो नित्यं जामाता दशमोग्रः इत्यपि रचना श्रूयते नाम एष एव तत्र वाक्यांशः अस्ति एव जामातौ दशमोग्रः एवम् इतः पूर्वमपि एतस्य प्रयोगः आसीत् वा अथवा स्वयमेव क्षेमेन्द्रेण प्रथमतः न तर्हि प्रथमतः एव प्रतिभाति परानं प्राप्य दुर्बुद्धे विषये मा प्राणेषु दयां कुरुः परान्नं दुर्लभं लोके ये परान्नं तत्र परान्नस्य विषये तत्र अधिकं चिन्तयन्ति परान्नं दुर्लभं लोके प्राणः जन्मनि जन्मनि तु इत्यपि रचनाः सन्ति एकः तत्र अस्ति विधिस्तु कमले शेते अस्तु ब्रह्मा विधिस्तु कमले शेते हरिष्येते महोदधो अस्तु हरो हिमालये शेते मन्ये मत्कुडशङ्कया मत्गुण इति हिंदी भाषायां वदन्ति खट्मल तो मत्गुण शङ्कया तद् हास्यं वर्तते तत्र पर्यङ्के इत्यादयः सन्ति हास्यविषये तत्र बहुभ्यः रचनाः मिलन्ति पुनरपि नाम सैद्धान्तिकं पक्षं स्मरामि अष्टविधं भवति हास्यम् इति तत्र मम्मटादिभिः निरूपितमस्ति प्रायशः